अयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका लता। आदौ मुख्य वार्ताः। पथ परिवहन राजमार्ग मन्त्री अद्य प्रतिपादितवान् यत् आगामि वर्षद्वयाभ्यन्तरे भारतस्य मार्गाः संयुक्त राज्य अमेरिका समानाः करिष्यन्ते। पुष्कर सिंह धामे श्वः मध्याहने उत्तराखण्डस्य नूतन मुख्यमन्त्रित्वेन शपथवचनानि गृहीष्यति। इजराइल देशस्य प्रधानमन्त्री नफ्ताली बेनेट अप्रैल मासस्य प्रथमे सप्ताहे भारतस्य आधिकारिकीं यात्रां विधास्यति। भारते साम्प्रतं यावत् 650 लक्षाधिक 81.1 कोटि जनाः सूच्यौषधं प्राप्तवन्तः। अपि च महिला क्रिकेट विश्व चषक प्रतियोगितायां भारतदलेन 10.1 धावनांकैः बांग्लादेश वृन्दं पराभूतम्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधं अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, उपाय चतुष्टयस्य संकल्पं च स्वीकुर्वन्तु, पूर्णम् औषधीकरणं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। इदानीं वार्ताः विस्तरेण। पथ परिवहन राजमार्ग मन्त्री नितिन गडकरी अद्य प्रतिपादितवान् यत् आगामि वर्षद्वयाभ्यन्तरे भारतस्य मार्गाः संयुक्त राज्यामेरिका समानाः करिष्यन्ते। तेन कथितं मार्गाणां संरचना संवर्धनेन देशे पर्यटन क्षेत्राय कृषिक्षेत्राय च वृत्यवसराः उत्पद्यन्ते। श्रीगडकरी लोकसभायां पथ परिवहन राजमार्ग मन्त्रालयम् अधिकृत्य प्रवर्तमानायाः चर्चायाः उत्तरं यच्छति स्म। अत्रान्तरे तेन लेह लद्दाख श्रीनगरेष् प्रचालितानां परियोजनानां विवरणम् अपि प्रस्तुतम्। श्रीनगरतः मुम्बईं यावत् केवलं सुष्ठु मार्ग निर्माणद्वारा यात्रा समयः अल्पीकृतः इत्येतदपि मन्त्रिणा विज्ञापितम्। तेन लोकसभा सूचिता यत् नवमार्गाणां निर्माणाय कर्तितानां वृक्षाणां पुनः रोपणाय सहस्रतः अपि अधिकाः कर्मिणः नियोजयिष्यन्ते। पुष्कर सिंह धामी श्वः मध्याहने उत्तराखण्डस्य नूतन मुख्यमन्त्रित्वेन शपथवचनानि गृहीष्यति। शपथग्रहण समारोहः राज्यस्य राजधान्यां देहरादून नगर्याम् आयोजयिष्यते। सूचनेयं भाजपादलस्य सूचना राज्य प्रमुखः मनवीर सिंह चौहानः प्रकाशितवान्। तेन सूचितं यत् शपथ समारोहे प्रधानमन्त्री नरेन्द्र मोदी अथ अन्ये केन्द्र प्रशासनस्य नेतारः सहभागं करिष्यन्ति। तावत् राज्ये शपथ समारोहस्य आयोजनाय सज्जताः विधीयमानाः सन्ति। प्रथमं तावत् उत्तराखण्डे भाजपादलस्य अनुक्रमं द्वितीयवारं विजयः अयम् अस्ति। उत्तरप्रदेशे योगी आदित्यनाथः अद्य राज्यस्य विधान परिषदः त्यागपत्रं प्रदत्तवान्। ध्येयं यत् सः गोरखपुरतः विधायकत्वेन चितः जातः अस्ति। सम्भाव्यते यत् सः मार्चमासस्य 25 दिनांके द्वितीयवारं उत्तरप्रदेशस्य मुख्यमन्त्रिपदाय प्रतिज्ञावचनानि स्वीकरिष्यति। गोवायाः मुख्यमन्त्रित्वेन पदासीनः भाजपादलस्य नेता च डॉ प्रमोद सावन्तः पुनरेकवारं मुख्यमन्त्रिपदाय शपथं ग्रहीष्यति। स्वीय मन्त्रिमण्डलेन सहकृतः डॉ प्रमोद सावन्तः अस्य मासस्य 28 तिथौ डॉ श्याम प्रसाद क्रीडांगणे प्रतिज्ञापयिष्यते। शपथ समारोहे प्रधानमन्त्री मोदी, गृहमन्त्री अमितशाहः, केन्द्रीय मन्त्री नितिन गडकरी अथ अन्ये चापि दलस्य वरिष्ठाः नेतारः उपस्थास्यन्ति। इजराइल देशस्य प्रधानमन्त्री नफ्ताली बेनेट अप्रैल मासस्य प्रथमे सप्ताहे भारतस्य आधिकारिकीं यात्रां विधास्यति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः निमन्त्रणं स्वीकृत्य सः दिनत्रयं यावत् भारते निवसिष्यति। विदेशमन्त्रालयस्य अनुसारं इजराइल प्रधानमन्त्रिणः प्रधानमन्त्रित्वेन एषा भारतस्य प्रथमा यात्रा भविष्यति। द्वयोः देशयोः मध्ये रणनैतिक सहभागितायाः 30 वर्षाणां पूर्तिम् उपलक्ष्य अथ भारतस्य स्वतन्त्रतायाः 75 वर्ष पूर्तिम् उपलक्ष्य इजराइल प्रधानमन्त्रिणः इयं यात्रा महत्वपूर्णा भविष्यति। भारत इजराइल देशयोः मध्ये रणनैतिक सहयोग क्षेत्रं सततं सुदृढं जायमानम् अस्ति।
संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारते साम्प्रतं यावत् 55 लक्षाधिक 81 शत कोटि जनाः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्य मन्त्रालयस्य अनुसारं गतदिने 58,000+ अपि अधिकाः जनाः कोविड सूच्यौषधं प्राप्तवन्तः। स्वस्थतामिति 98.74 परिमिता अस्ति। गते अहोरात्रे 2,000+ अपि अधिकजनाः आरोग्यं प्राप्तवन्तः। समाने एव समये देशे 49,500+ महामार्याः नूतनानि प्रकरणानि पुष्टिंगतानि। प्रधानमन्त्री नरेन्द्रमोदी श्वः कोलकातायाः विक्टोरिया स्मारक भवने विप्लोबी भारत वीथिकायाः उद्घाटनं करिष्यति। शहीद दिवसम् उपलक्ष्य अयं समारोहः आयोज्यते। श्वः सायं 6 आयोक्ष्यमाणे एतस्मिन् कार्यक्रमे प्रधानमन्त्री दृश्य श्रव्यतन्त्र माध्यमेन सम्मिलितः भविष्यति। अत्र वीथिकायां ब्रिटिश शासनकाले स्वतन्त्रता प्राप्त्यर्थम् आचरितानां स्वतन्त्रता सेनानीनां स्वतन्त्रतायै विहितानां क्रान्तिकारी पदक्षेपाणां योगदानं प्रदर्शयिष्यते। नववीथिकायाः निर्माणस्य उद्देश्यं स्वतन्त्रता वर्षे उत्थापितानां ऐतिहासिकानां महत्वपूर्ण पदक्रमाणां च सूचना प्रदानम् अस्ति। वीथिकायाः उद्घाटनानन्तरं श्रीमोदी तत्र एकां जनसभां चापि सम्बोधयिष्यति। अरबदेशानां 36 सदस्य समन्वितं प्रतिनिधिमण्डलमेकं केन्द्रशासित प्रदेशस्य जम्मूकश्मीरस्य श्रीनगरं सम्प्राप्तवत्। यात्रायाः उद्देश्यं श्रीनगरे निवेशावसराणाम् अन्वेषणं मिथः सुदृढ सहयोग संवर्धनं चास्ति। जम्मूकश्मीरस्य राज्यपालः मनोज सिन्हा एतेभ्यः अरब उद्यमिभ्यः रात्रिभोजं प्रदत्तवान्। एते अरब उद्यमिनः उद्योग प्रमुखाश्च 4-दिवसीय यात्रायै जम्मूकश्मीरं समागताः सन्ति। मनोज सिन्हा प्रतिपादितवान् यत् सः निवेशदृशा जम्मूकश्मीरं सर्वाधिक सफल राज्यत्वेन निर्मास्यति। महार्घता विषयम् उद्दिश्य राज्यसभायाः अद्यतनीयं सत्रमपि विपक्षिदलानां गतिरोधत्वात् स्थगितम्। विषयेऽस्मिन् विगतेभ्यः दिनत्रयेभ्यः गतिरोधः यथावदेव अस्ति। सहैव राजगसमूहेन सह वामपन्थिदलैः कृतकोलाहलकारणेन वारमेकं स्थगनानन्तरं राज्यसभायाः कार्यजातम् आदिनं स्थगितम्। राज्यसभायाः सभापतिना एम वेंकैया नायडू वर्येण उक्तं यत् साम्प्रतिकानां जलसंसाधनानां तेषां सतत प्रबन्धनस्य च महत्वं दर्शयित्ं अद्य विश्वजलदिवसः परिपाल्यते। सदनं सम्बोधयता श्रीनायडू वर्येण उक्तं यत् विश्व जल दिवसाय वर्षेऽस्मिन् संयुक्तराष्ट्रस्य ध्येय विषयमस्ति भूजलम् अदृश्यस्य दृश्यमानी कारणम्। अद्य विश्व जल दिवसः अस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रत्येकस्य जलकणस्य रक्षणाय जनाः आहूताः। दिवसोऽयं स्वच्छ जलस्य महत्वं जलसंसाधनानां च सातत्यतया कुशल प्रबन्धने च ध्यानं केन्द्रयति। स्वच्छस्य सुरक्षितस्य च जलाभावे 20 कोट्युत्तराब्दि अब्ज असंख्याकानां जनानां समस्याम् अपि रेखांकयति। अपि च वैश्विक जलसंकटस्य समाधानाय दृढतम निर्णयाय अपि आह्वानं करोति। विश्व जल दिवसस्य उद्देश्यं विशेषरूपेण सतत विकास लक्ष्यानुसारि 30-2000 वर्षं यावत् सर्वेभ्यः जलं स्वच्छतायै च एकाग्रीकरणम् अस्ति। महिला क्रिकेट विश्वचषक प्रतियोगितायां भारतदलेन 10-100 धावनांकैः बांग्लादेशवृन्दं पराभूतम्। स्पर्धेयं सेडन क्रीडांगणे आयोजिता आसीत्। प्रथमं क्रीडता भारतीय महिलावृन्देन 7 क्रीडकानां क्षतिपुरस्सरं 29-200 धावनांकाः अर्जिताः आसन्। भारताय सर्वाधिक धावनांकान् यष्टिका भाटिया निर्मितवती। प्रत्युत्तरे 40.3 क्षेपचक्रेष् बांग्लादेशेन केवलं 19-100 धावनांकाः अर्जिताः।